अश्वत्थस्तोत्र श्रीनारद उवाच अनायासेन लोकोऽयं सर्वान् कामान् वाप्नुयात् सर्वदेवात्मकं चैकं तन्मे ब्रूहि पितामह ब्रह्मोवाच शृणुदेव शुद्धम् शुद्धं सर्वात्मकं तरुं यत्र दक्षिणतो लोका सर्वान् कामान् समुश्रुते अश्वत्थादक्षिणे रुद्रा पश्चिमे विष्णुरास्थिता ब्रह्मा चोत्तरदेशस्थ पूर्वे त्विन्द्रादिदेवता स्कन्दोपस्कन्दपत्रेषु गोविप्रमुनयस्तथा मूलं वेदापयज्ञा संस्थिता मुनिपुङ्गवा पूर्वादिदिक्षुसंज्ञाता नदी नदसरोब्धया तस्मात् सर्वप्रयत्नेन यश्वत्थं संश्रयेद्बुधा त्वं क्षीर्यफलकश्चैव शीतलस्य वनस्पते त्वामाराध्यनरोविन्द्या दैहिकामुष्मिकं फलम् चलज्जलाय वृक्षाय सर्वदाश्रितविष्णवे बोधिसत्त्वाय देवाय यश्वत्थाय नमो नमः अश्वत्थयस्मान्त्वयि वृक्षराज नारायणी तिष्ठति सर्वकाले अथाश्रुतस्त्वं सततं तरुणां धन्योऽसि चारिष्टविनाशकोऽसि क्षीरदस्त्वं च एहेन येन श्रित्वा निवेशते सत्तेन तेन वृक्षेन्द्र मामपि श्रीनिर्विशेताम् वसुनाथ वसुनाथशिरोमणि नारायणोऽसि देवानां वृक्षराजोऽसि पिप्पला अग्निगर्भ अग्निगर्भशमीगर्भ देवगर्भप्रजापति हिरण्यगर्भो भूगर्भो यज्ञगर्भो नमोऽस्तु ते आयुवरं वर्च प्रजापशुवसौनि च ब्रह्मप्रज्ञा च मेधाञ्च त्वं नो देही वनस्पते सततं वरुणो रक्षेत त्वामारा दृष्टिराश्रयेत् परितस्त्वा निषेवन्तादृशाणि सुखमस्तु ते अक्षिस्पन्दं भुजं स्पन्दं दुःस्वप्नं दुर्विचिन्तनं शत्रूणाञ्च समुत्थानं यश्वत्थशमयप्रभो अश्वत्थाय वरेण सर्वेश्वर्यप्रदायिने नमो दुःस्वप्नाशाय सुस्वप्नफलदायिने मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रताशिवरूपाय वृक्षराजाय ते नमः यन्द्वष्टामुच्यते रोगै स्पृष्ट्वा पापै प्रमुच्यते यदाश्रया चिरज्जीवि तमश्वत्थं नमाम्यहम् अश्वत्थसमुभापागसुभगप्रियदर्शन इष्टकामांश्च दे मे देहि शत्रुभ्यस्तु पराभवम् आयुप्रजाधनं धान्यं सौभाग्यं सर्वसंपदं। देहि देवं महावृक्ष त्वामहं चरणं गता रुग्रजुषाममन्त्रात्मा सर्वरूपी परात्परा अश्वत्थो वेदमूलस ऋषिभिः प्रोच्यते सदा ब्रह्महा गुरुः चैव दरिद्रो पीडिता आवृत्यो लक्ष ततः श्रोतमतेत् सुखी भवेत् ब्रह्मचारी हृदिशासी तद्बाशायी पपोपहत पपोपहतचित्तोऽपि व्रतमतेत समाचरे एका हस्तं द्विहस्तं वा कुर्याद्दोन्मन्लेपनम् अर्चेत पुरुषसूक्तेन प्रणवेन विशेषता मौनिप्रदक्षिणं कुर्यात् प्रागुप्तफलभाग् भवेत् विष्णोर्नामसहस्रेण यश्चुतस्यापि कीर्तनात् पदे पदान्तरगत्वा करचेष्टा विवर्जिता वाचास्तोत्रं चतुरंग प्रदक्षिणं चतुरङ्गप्रदक्षिणम् अश्वत्थास्थापितो येन तत्कुलं स्थापितं ततः धनायुशास्त्रं रुद्धिस्तु नरकातारयेत्पितृन् अश्वत्थमूलमाश्रित्य शाकादोऽन्तकता नता एकस्मिन् पूजिते विप्रे कोटिब्राह्मणभोजनाम् अश्वत्थमूलमाश्रित्य जप होमासुरार्चनात् अक्षयं फलमाप्नोति ब्रह्मणो वचनं यथा एवमाश्वास्तितोऽश्व सदाश्वासाय कल्पिते यज्ञार्थछेदितेश्वत्थे यक्षयं स्वर्गमाप्नुयात् चिन्नो येन छेदिता पितृदेविता अश्वत्था पूजितो यत्र पूजिताः सर्वदेवताः इति श्री अश्वत्थस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु श्रीस्वामी समर्थ